अपठित अवबोधनम। अपठित गद्यांश द्वारा छात्रों के स्वतः पठन कौशल का विकास होता है। शब्दों एवं अर्थों को समझकर उत्तर देने की क्षमता इससे विकसित होती है। भाषा कौशल एवं लेखन क्षमता के विकास हेतु अपठित गद्यांश का अभ्यास आवश्यक है। ध्यान रखने योग्य बातें। सर्वप्रथम गद्यांश को 3 से 4 बार ध्यान से पढ़ें। गद्यांश में प्रयुक्त अव्ययों तथा विभक्तियों को पूरे ध्यान से पढ़ें। किसी शब्द का अर्थ न स्पष्ट होने पर वाक्य के आधार पर अर्थ ग्रहण करने का प्रयास करें। अधोलिखितम गद्यांशम पठित्वा प्रश्नानाम उत्तराणि संस्कृतेन लिखत। महाभारतम वेदव्यासा परनाम ध्येयेन कृष्णद्वैपायनेन प्रणीतम वर्तते। वेदव्यासः पुराणादीनामनेकेषां ग्रन्थानाम् अपि रचयिता। असौ कौरव पाण्डवानां पितामहः आसीत्। स एव वेदमन्त्रान् 4 संहितासु विभक्तवान्, यस्माद् हेतोः वेदव्यासः इति तस्य संज्ञा जाता। अनेन महाभारते महाभारतयुद्धस्य कौरव-पाण्डवानामैतिह्यस्य वर्णनं कृतम्। अस्मिन् ग्रन्थे नैके व्यावहारिकाः आध्यात्मिकाश्च उपदेशाः विद्यन्ते। श्रीमद्भगवद्गीता महाभारतस्य अंशो वर्तते, यत्र श्रीवेदव्यासेन श्रीकृष्णमुखारविन्दमाध्यमेन निष्कामकर्मणो अध्यात्मविद्यायाश्च अपूर्वः उपदेशः प्रस्तुतः। अस्मिन् ग्रन्थे 18 अध्यायाः विद्यन्ते। श्लोकानां च संख्या 1000 वर्तते। कुरुक्षेत्रे 18 दिवसपर्यन्तं कौरव-पाण्डव मध्ये भीषणं युद्धम् अभवत्, यस्मिन् असंख्याः योद्धारः दिवङ्गताः। मोहग्रस्तं अर्जुनं युद्धक्षेत्रे श्रीकृष्णः यत् उपदिश्यति तदत्र 18 वर्णितम्। प्रश्नाः एकपदेन उत्तरत्। वेदव्यासस्य अपरनाम किम् आसीत्? वेदव्यासः केषां पितामहः आसीत्? गीतायां कति अध्यायाः सन्ति? उत्तरम् कृष्णद्वैपायनः। कौरव-पाण्डवानाम् 18। ख पूर्णवाक्येन उत्तरत्। महाभारते कस्य वर्णनं कृतम्? गीतायां श्रीवेदव्यासेन कीदृशः उपदेशः प्रस्तुतः? महाभारतयुद्धे किम् अभवत्? उत्तरम् महाभारते महाभारतयुद्धस्य कौरव-पाण्डवानामैतिह्यस्य वर्णनं कृतम्। अस्मिन् ग्रन्थे नैके व्यावहारिकाः आध्यात्मिकाश्च उपदेशाः विद्यन्ते। गीतायां श्रीवेदव्यासेन श्रीकृष्णमुखारविन्दमाध्यमेन निष्कामकर्मणो अध्यात्मविद्यायाश्च अपूर्वः उपदेशः प्रस्तुतः। महाभारतयुद्धे कुरुक्षेत्रे 18 दिवसपर्यन्तं कौरव-पाण्डव मध्ये भीषणं युद्धम् अभवत्, यस्मिन् असंख्याः योद्धारः दिवङ्गताः। निर्देशानुसारम् उत्तरत्। पुराणादीनामनेकेषाम् इति पदस्य विच्छेदः लिखत। असंख्याः इति पदस्य विशेष्य पदं लिखत। विभक्तवान् पदे प्रयुक्तः प्रत्ययः कः? उत्तरम् पुराणादीनाम् अनेकेषाम् योद्धारः क्तवतु। 2 अति प्राचीन काले श्रवणम् एव प्रधानं विद्यासाधनम् आसीत्। कालक्रमेण लेखन पद्धतिः आरब्धा। इदानीं संगणक यंत्र युगम् अस्ति। संगणक यंत्र द्वारा ध्वनि यंत्र द्वारा आविष्कृते दर्शन श्रवण माध्यमे इदानीं विद्यासाधने स्तः। किम् एषा प्रक्रिया मानव समाजस्य विकासं प्रदर्शयति अथवा विकारम् इति तावत् चिन्तनीयम्। गुरोः मुखात् श्रवणम्, गुरोः सन्निधानम्, शिष्यस्य अवधानम्, गुरुशिष्ययोः वात्सल्यं च ज्ञानसम्पादनं पोषयति। कदाचित् शिष्यस्य अनवधाने गुरुः तं सावधानं करोति स्म। गुरोः सन्निधाने शिष्यः आत्मीयतां वात्सल्यं च अनुभवति स्म। यन्त्रमाध्यमेन श्रवणे
किन्तु न सावधानतायाः बोधः न आत्मीयानुभवः। अतः यन्त्रश्रुत्या ज्ञानं दुर्लभम् एव। व्यक्तित्व निर्माणं च अपि दुर्लभम्। गुरोः सन्निधाने शिष्यः न केवलं ज्ञानं प्राप्नोति, अपितु सदाचारं, स्वावलम्बनं, सार्थक जीवन निर्वाह दृष्टिः च अपि बोधयति। शिष्यस्य शारीरिक मानसिक विकासाय आवश्यकं गुरुशिष्योः सम्बन्धः। कुम्भकार घटयोः इव मालाकार पादपयोः इव वा एषः सम्बन्धः। प्रश्नाः एकपदेन उत्तरत्। यन्त्रश्रुत्या किं दुर्लभम्? कस्य सन्निधानं शिष्यस्य विकासाय आवश्यकम्? इदानीं दर्शन श्रवण माध्यमे के स्तः? उत्तरम्। ख पूर्णवाक्येन उत्तरत्। गुरोः सन्निधाने शिष्यः किं किं बोधयति? गुरुशिष्ययोः सम्बन्धः कीदृशः? गुरुशिष्ययोः सम्बन्धः कस्मै आवश्यकम्? उत्तरम्। निर्देशानुसारम् उत्तरत्। प्रदर्शयति इत्यत्र उपसर्गः कः? अवधानम् इत्यस्य विलोमपदं लिखत्। गद्यांशात् द्वे अव्ययपदे चित्वा लिखत्। चित्रवर्णनम्। प्रदत्तं चित्रं दृष्ट्वा मञ्जूषातः पदानि चित्वा पञ्चवाक्यानि लिखत। मञ्जूषा रक्षाबन्धनस्य श्रावणमासस्य श्रावणे हिन्दुजनाः स्त्रीभिः भगिन्यः रक्षासूत्राणि प्रसिद्धं तिलकं समाजे स्वभ्रातुः। पत्र लेखनम। पत्र लेखन अभ्यास को परिशिष्ट में रखने का उद्देश्य है छात्रों का संस्कृत की समझ में उत्तरोत्तर विकास। इस कक्षा तक आकर छात्रों में वाक्य विन्यास तथा अर्थबोध की क्षमता विकसित हो जाती है। पत्र लेखन द्वारा अपनी अभिव्यक्ति को प्रस्तुत करने का अभ्यास आवश्यक है। इस हेतु रिक्त स्थानों की पूर्ति द्वारा पत्र को पूर्ण कर छात्र अपनी लेखन क्षमता को सिद्ध कर सकते हैं। यहाँ ये पत्र छात्रों के अभ्यासार्थ प्रस्तुत हैं। निज भगिन्याः विवाहे सम्मिलितार्थे प्रधानाचार्यं प्रति अवकाशपत्रे रिक्तस्थानानि मञ्जूषापद सहायतया पूरयत्। सेवायां श्रीमन्तः प्रधानाचार्यः महोदयः राजकीयः कन्या विद्यालयः देहरादून नगरस्य। विषयः अवकाश प्रदानार्थम् आवेदन पत्रम्। श्रीमान् सविनयं निवेदनम् इदमस्ति यत् अहं भवतः विद्यालये 8मी कक्षायाः छात्रो अस्मि। अद्य मम भ्रातुः विवाहः अस्ति। अतः अहम् अद्य विद्यालयम् आगन्तुं न शक्नोमि। कृपया माम् एकदिवसस्य अवकाशं प्रदाय अनुगृह्णन्तु भवतः। सधन्यवादः। दिनाङ्कः 5/12/2022। भवतः आज्ञाकारिः शिष्यः क ख ग 8म कक्षास्थ।